विज्ञापनार्ह विरलाव सरानवाप्त्या मन्दोद्यमे मयि दवीयसि विश्वमातुः अव्याजभूतकरुणा पवनापविद्धा न्यन्तः स्मराम्यहं पाङ्गतरङ्गितानि आवेद्यतामविदितं किमताप्यनुक्तं वक्तव्यमान्तररुजोपशमायनालम् इत्यर्थ्यसे किमपि त्वक्ष्वने निदातुं मातः प्रसीद मलयध्वज पाण्ड्यकन्ये आक्रन्दितं रुदितमाहतमानने वा कस्यार्धमस्तु हृदयं किमतः फलं वा यस्या मनो द्रवति या जगतां स्वतन्त्रा तस्यास्तवाम्ब पुरतः कथयामि खेदम् पर्याकुले मनसि वाचि परिस्खलन्त्याम् आवर्तगर्त इव चच्चिषि गूर्णमाने कस्तेऽपि दास्यति शिवे ममतामवस्थां काले दयस्व कथयामि तवाधुनैव भक्तिं करोतु नितरां सुरजातिमात्रे ग्रामीणजन्तुरिव पौरजनेषु लोकः अन्यत्र देवि भवदीयपदारविन्दा दाकृष्यमानमपि मे हृदयं न याति अङ्गीकुरु त्वमवधीरय वा वयं तु दासास्तवेति वचसैव जयेम लोकान् एवावतैव सुकरो ननु विश्वमातः उद्दण्डदण्डधर किङ्करमौलिभङ्गः वेदान्तवाक्यजनितं विमलं विचारैः आसाद्य बोधमनुचिन्तनतोपरोक्षं मुक्तिं व्रजन्ति मनुजा इति सूक्तिमाद्या मालम्ब्य कस्तरितुमर्हति शैलकन्ये एकैकवेदविषयाः कति नाम शाखा स्तासां शिरांसि कति नाम पृथग्विधानि अर्थावबोधविदुरोक्षरलाभ एव केषां नृणां कतिभिरस्तु शरीरबन्धैः न्यायाः परस्परविभिन्नदिशः सहस्र मुच्चावचानि च भवन्त्युपबृंहणानि एवं स्थिते गिरिसुते निगमोपलानां तात्पर्यसारमवधारयितुं क्षमः कः अस्वच्छरग्रह विधिर्जनुषां सहस्रै रापाततो भवतु नाम ततोऽर्थबोधः दुर्वादिकल्पितविकल्पतरङ्गसान्द्रान् दुष्पूर्वपक्षजलदीन् कथमुत्तरेयः ब्रह्मेति शक्तिरिति बन्धविमोचनीति मायामयीति मदनान्तकवल्लभेति सप्ताष्टशब्दपरिवर्तनमात्र एव सामर्थ्यमावहति शास्त्रपरिश्रमोऽयं तस्यै प्रसीदसि गिरीन्द्रसुते य इत्थं सम्पादयेत शनकैरपरोक्षबोधं यस्मै प्रसीदसि स च क्षमतेव बोद्धु मित्तं परस्परसमाश्रयमेतदास्ते आकर्ण्यत्वमिममभ्युपगम्य वादं जानातु कोऽपि यदि वा हृदयं श्रुतीनां तस्याप्य संज्ञभवबन्धशतार्जितोऽयं द्वैतभ्रमो गलतु जन्मशतैः क्रियब्धिः काले महत्य नवदावपतन् क्वदापि वक्त्याप्यति मे जनुषि कोऽपि गतिं लभेत इत्थं समर्थनविधिः परमागमानं पर्यायसूक्तिविधया नयनं नर्त्ये एकापवर्गसमये जगतोपवर्गः सर्वापवर्गसमये पुनरस्तशङ्कः ईदृग्विधं कमपि पक्षमिहावलब्ध्यं स्थातुं सुखं क्षममनेव पता प्रवृत्तैः अभ्यस्य वेदमवधार्य च पूर्वतन्त्र मालच्च शिष्टचरितानि पृथग्विधानि अध्यापनादिभिरवाप्य धनं च भूरि शर्माणि मातरलसाः कथमाचरेयुः आयस्य तावदपि कर्म करोतु कश्चित् तेनापि मातरधिकं किमिवानुभाव्यम् अस्ते सुखं यैह भारतवर्षसीम न्यास्ते स किञ्चिदित उत्तरतोपसृत्य
कर्म त्यजेम यदि नूनमदपतेम यद्याचरेम न कदापि भवं तरेम कर्मत्वजेदिति चरेदिति च प्रवृत्ताः भावेन केन निगमा इति न प्रतीमः कर्मण्यकर्मविधिरेष यदाचरन्ति कर्माणि तत्तदनुबन्धजिहासयेति सत्यं तथाभिनवो भविता न बन्धः प्राचीनबन्धहरणे क इवाभ्युपायः प्रारब्धकर्म कियदारभते क्रियद्वा प्रारप्यस्यते कियदिदं क इवावदत्तां कालक्रियानिव मया प्रतिपालनीयो यस्य क्षणार्धमपि कल्पश तत्त्वमेति पुंसक्षणार्धमपि संसरणाक्षमस्य सांज्ञातयः शरणयो न विशन्ति कर्णं संख्याक्य गाङ्गसिकताः सकलाश्च सूक्ष्मा भुङ्क्ष्वेति वागिव महाक्षुद यार्दितस्य भक्तिस्तु का यदि भवेद्रतिभावभेद स्तत्केवलान्वैतया विफलैव भक्तिः प्रीतिस्त्वयि त्रिजगदात्मनि कस्य नास्ति स्वात्मदुह्नो न खलु सन्ति जना श्रीलोक्याम् आत्मा समस्तजगतां भवतीति सम्य निज्ञाज्ञ यद्वि तनुते त्वयि भावबन्धं सा भक्तिरित्यभिमितं यदि सिद्धमिष्टं व्यक्तं विशेष्यमलमस्तु विशेषणं नः स्वात्मेतस्त्वमवधार्य परत्वबुद्ध्या यत्प्रीयते गुरुजनेष्विव सैव भक्तिः स्यादेतदेवमियमेव तु मे जिहास्या द्वैतभ्रमात्मिकमधिकं भवबन्धमूलं सेवैव भक्तिरिति कर्मपथप्रवेशः सेव्यप्रसादफलका किल कर्मसेवा ध्यानप्रवाहयेच्छेन्मता तृतीयः प्रागेव मातरयमाकलितोऽभ्युपायः अत्रैव दास्यसि विमुक्तिमथापि याचे मातः शरीरपतनं मणिकर्णिकायाम् अस्तु स्वकृत्यमनुकम्पनमीश्वराणां दास्यस्य कर्म करतैव तथा स्वकृत्यं सद्यो भवे सुकृतिनामुपदेशलाभः पापात्मनां बहुतिते समये व्यतीते इत्यादिभिः किल पुराणवचोभिरम्भ वारणसीमपि न याचितुमुत्सुकोऽस्मि आक्रान्तमन्तर्भिः मदमत्सराद्यैः गात्रं बलीफलितरोगशतानुविद्धं दारैः सुतैश्च गृहमावृतमुत्तमार्णैः माता कथं भवेतु मे मनसः प्रसादः धन्याः कति त्रिभुवने परमोपभाग्यं संसारमेव परमेश्वरि भावयन्तः आभासरूपमवबोधमिमं समेत्य क्लिश्ये कियदहं त्वमुना भवेन का संस्कृतिः किमपचारनिबन्धनेयं कीदृग्विधस्य तव किं क्षतमेतयेति प्रश्ने तु नास्ति कुशलप्रतिवक्तुमेव खेदस्तु मे जननि कोऽप्ययमेवमास्ते एवं गतस्य मम साम्प्रतमेतदर्ह मत्रेदमौपयिकमित्तमिदं च साध्यम् अस्मिन् प्रमाणमिदमित्यपि बोद्धमम्ब शक्तिर्न मे भुवनसाक्षिणि किं करोमि ज्ञायते मम हितं नितरामुपायो दीनोऽस्मि देवि समयाचरणक्षमोऽस्मि तत्त्वामनन्यशरणः शरणं प्रपद्ये मीनाक्षि विश्वजननीं जननीं ममैव किञ्चित् मया श्रुतिषु किञ्चिदिवागमेषु शास्त्रेषु किञ्चिदुपदेशपतेषु किञ्चित् आज्ञातमस्ति यदतो भवतीं वरीतुं गोप्त्रीति काचिदुदपद्यत बुद्धिरेषा ब्रह्मैवमेवमहमेष तदाप्युपाय इत्यागमार्थविदुरा प्रथमे दयार्हाः त्वद्रक्षकत्वगुणमात्रविदो द्वितीया इत्यर्थये सदधिकारनिरूपणाय माता करोषि ममतां मयि यावदीश तावद्यते मम ततः किमिवास्ति साध्यं मामित्यमित्यमुपयुङ्क्ष्वन विस्मरेति किं स्वामिनं त्वरयते क्वचन स्वभृत्यः त्याज्यं त्यजानि विहितं च समाचराणि नित्येषु शक्तिमनिरुध्य हि वर्तितव्यं तद्बुद्धिशक्तिमनुरुध्य न कार्यशक्ति मित्येतदेव तु शिवे विनिवेदयामि आत्मैव भारयति त्वं त्वय्यो निदत्ते
सोऽङ्घानि कानि कलयत्वलसः प्रपत्तेः विश्वस्य साक्षिणि विलक्षणलक्षणाया विस्रम्भसम्पदीयमेव समस्तमङ्गं त्वत्प्रेरणेन निमिषतः श्वसतोऽपि मातः प्रामादिकेऽपि सति कर्मणि मे न दोषः मात्रैव दत्तमशनं ग्रसतः सुतस्य को नाम वक्ष्यति शिशोरतिभुक्तिदोषं मुक्तिं निषादयिषितां निज एव बुद्ध्या प्रारब्धकर्म भवतु प्रतिबन्धहेतुः त्वामेव साधनतयापि समाश्रितानां तुल्यं तदम्बयति कस्तव वीरवादः प्रारब्धकर्म गिरिजे भवदाश्रितानां मन्यत्त संक्रमय नाशय वा समूलं मर्त्याश्च कल्वपि विषं वपुषि प्रसक्तं संक्रामयन्ति परतोऽपि च नाशयन्ति त्वद्दर्शनश्रवणचिन्तनवन्दनादि स्वच्छानि देवि विनियुज्य यथाधिकारं रच्चेत्य संज्ञ भवसंवृतयैव मैत्र्या रुन्द्यां यदि स्थिरममून्य दुनैव न स्युः त्रातव्ययेषति चेत् करुणामयी स्या त्रायस्व किं सुकृतदुष्कृतचिन्तया मे कर्तुं जगत्तिरयुतुं च विशृङ्खलायाः कर्मानुरोध इति कं प्रति वञ्चनेयं त्वय्यार्पितं प्रथममप्ययज्वनैव स्वात्मार्पणं विदधता स्वकुलं समस्तं का त्वं महेशि कुलदासमुपेक्षितुं मा को वानुपासितुमहं कुलदेवतां त्वां मोढ्यादहं शरणयामि सुरान्तरं चे किं तावता स्वमपि तस्य भवामि मातः अज्ञानतः परगृहं प्रविशन् परस्य स्वत्वं प्रयास्यति पशुः किमु राजकीयः आदाय मूर्धनि वृतैव भरं महान्तं मूर्खा निमज्जत कथं भवसागरेऽस्मिन् विन्यस्य भारमखिलं पदयोर्जनन्या विस्रब्धमुत्तरत पल्वलतुल्यमेनं क्वेदं पतिष्यति वपु क्व ततोऽनुगम्यं को दण्डयिष्यति कियतं मनेह संवा किं तस्य सन्तरणसाधनमित्यनन्ता चिन्ता स्थिता त्वयि शनैरवतारिता सा ज्ञानं विषेयमतु तेन विनोद्वरेयं प्रारब्धमप्यपलपेयमुतानुरुन्द्याम् इत्थं सकृत् प्रपदनैकवशं वदाया मातुर्मयी प्रववृते महतीह चिन्ता एतज्जडाजडविवेचनमेतदेव चित्यादितत्त्वपरिशोधनकौशलं च ज्ञानं च शैवमिदमागमकोटिलभ्यं मातुर्यदङ्घ्रिद्रयुगले निहितो मयात्मा षट्त्रिशदावरणमध्यजुषि त्वदड्गौ हालस्य नाथदयिते निहितो मयात्मा भूभूतल त्रिदिववर्तिषु कः क्षमेत त्वच्चक्षुषादि निभृतेन निरीक्षितुं मा बन्धं हरिष्यसि सुखं वितरिष्यसीति निश्चप्रचं निखिलमम्ब तदास्थ एव सम्प्रत्यहं त्वयि निधाय भरं समस्तं या निर्वृणोमि किमितोऽपि ममापवर्गे काशां निपातय वपुः श्वपचालयेवा स्वर्गं नय त्वमपवर्गमधोगतिं वा अद्यैव वा कुरु दयां पुनरायतौ वा का सम्भ्रमो मम धने धनिनः प्रमाणं नाहं सहे तव कथा श्रवणान्तरायं नाहं सहे तव पदार्चन विच्युतिं वा मोक्षं दिशे तदविरुद्धमिदं न चेत्या नैवास्तु मातरपवर्गमहोपसर्गः आचूडमाचरणमम्ब तवानुवार मन्तस्मरं भुवनमङ्गं आनन्दसागरतरङ्ग परम्परापि रान्दोलितो न गणयामि गतान्यहानि पाषाणतोऽपि कठिने शिरसि श्रुतीनां प्रायः परिक्रमवशादिव पाटलाभम् अम्बस्मरेयममृतार्णवमातलब्ध हय्यङ्गवीनसुकुमारमिदं पदं ते ये नाम सन्ति कुचिचित्
गुरविश्रीलोक्यां तेषामपि स्वयमुपेतवता गुरुत्वं पादेन मूर्ध्नि विधृतेन वयं तवाम्ब संसारसागरमिमं सुखमुत्तरामः साधारणे स्मरजये नितिलाक्षि साध्ये भागी शिवो भजतु नाम यशः समग्रं वामाङ्ग्रमात्रकलिते जननी त्वदीये का वा प्रसक्तिरपि कालजये पुरारेः स्यात् कोमलं यदि मम विश्वमातः त्वत्पादयोर्मृदुलयोस्तव पादुकास्तु स्यात् कर्कशं यदि करग्रहणे पुरारेः अस्मादिरोपणविधौ भवतु उपयोगः प्रस्निग्धुमग्धरुचिपादतले भवत्या लग्नं दृढं यदिह मे हृदयारविन्दं येषैव साग्रभुवनद्विषतीपतित्व साम्राज्यसूचनकरी तव पद्मरेखा अप्राकृतं मृदुलतामविचिन्त्य किञ्चित् तालम्बितासि पदयोः सुदृढं मया यत् तन्मे भवार्णवणिमज्जनकातरस्य मातक्षमस्व मधुरेश्वरि बालकृत्यं यत्रा नमन् पशुपतिः प्रणयापराधे मन्दं किल स्पृशति चन्द्रकलाञ्चलेन पुष्पार्चनेऽपि मृदितं पदयोर्युगं त मातस्तुदन्ति न कथं पुरुषा गिरो मे अव्याजसुन्दरमनुत्तरमप्रमेयमप्राकृतं परममङ्गलमङ्घ्रिपद्मं संदर्शयेदपि सकृद्भवती दयार्दा द्रष्टास्मि केन तदहं तु विलोचनेन दिव्यादृशोऽपि दिविष ग्रहणोचितानि वस्तूनि काममवधारयितुं क्षमन्ते त्वन्मात्रवेद्यविभवे तव रूपदेये त्वद्भाव एव शरणं परिशेषितो नः अस्मिन् महात्यनवधौ किल कालचक्रे धन्यास्तु ये कतिपये शुकयोगिमुख्याः लीनास्त्वदङ्घ्रिद्रयुगले परिशुद्धसत्त्वान् तानात्मनस्तवः न कानवधारयामः आशैशवान् ममतया कलितस्त्वया सा भ्रातृण्यमम्ब तव लम्बुमनामृगाङ्कः स्वात्मानमेव नियतं बहुधा विभज्य त्वत्पादयोर्विनिदधे नकरापदेशात् नान्तप्रवेशमयते किमपि श्रुतं मे नास्तिक्यवादशिलया प्रतिरुध्यमानं त्वत्पादयाम्यहमिमां महतीमदस्ता त्वादोपदकेन कियता परदेवतायाः सन्नाहिभिः यमभटैः परिवार्यमाने मय्यर्भके करुणया स्वयमापयन्तन्त्याः आकर्णयेयमपि नाम विरामकाले मातस्तवाङ्ग्रमणि नूपुरशिञ्जितानि ब्रह्मेशकेशमुखैर्बहुभिः कुमारैः पर्यायतः परिगृहीत विमुक्तदेशम् उत्सङ्गमम्ब तव दास्यसि मे कदा त्वं मातृप्रियं किल जडं सुतमामयन्ति ऊरो शिरस्तव निवेश दया वितीर्ण संव्यानपल्लव समीर विनीतखेदम् अत्रैव जन्मनि विभोः परमोपदेश मा कर्ण्ययेयमपि किं मणिकर्णिकायां काञ्चीगुणग्रथितकाञ्चन चेलदृश्य चण्डातकांशु कविभापरभागशोभि पर्यङ्गमण्डलपरिष्करणं पुरारेः ध्यायामि ते विपुलमम्ब नितम्बबिम्बं गर्भे निवेश भुवनानि चतुर्दशापि संरक्षितुं कलितनिश्चितया भवत्या प्राकारमेव रचितं परितोऽपि नून मुहे सुवर्णमयमेधुरषड्बन्धं मुक्ताश्च कल्वपि यदि त्रिपुरे भवत्याः स्तन्याशया स्तनतटं न परित्यजन्ति अस्माकमुद्भट भवज्वरतापिताना माद्रीभवन्तु वदनानि कुतो न हेतोः नष्टोपलब्धमधिगत्य शिशुं चिरान्मा वात्सल्यविधृतह्यदः परदेवतायाः क्लिद्धपयोदरविनिः मुक्ताश्च कल्वपि यदि त्रिपुरे भवत्याः स्तन्याशया स्तनतटं न परित्यजन्ति
अस्माकमुद्भट भवज्वर तापिताना माद्रीभवन्तु वदनानि कुतो न हेतोः नष्टोपलब्धमधिगत्य शिशुं चिरान्मां वात्सल्यविद्रुतह्यदः परदेवतायाः चेदत् पयोदरविनिः श्रुतदुग्धबिन्दु निष्यन्दपङ्कितरिव दीव्यति हारयष्टिः यत्तद्वनर्जुन मनोमयमैक्षवं ते तस्यास्तु देवि हृदयं मम मूलदेशः चापादिरोपणविधौ चरणाञ्चलेन सम्भाव्यते किल समाक्रमणं कदाचित् अस्ताय दारुणतरं कमपि स्वभावमत्यन्तदुष्कृतकृतमपि शिक्षणाय गृह्णासि सायकपदे कुसुमान्यमूनि मातसुतेषु महती किल रुचतेयं पाशं सृणिं च करयोस्तव भावयन्तः संस्तम्भयन्ति वशयन्ति च सर्वलोकं चापं शरं च सकृदम्ब तव स्मरन्तो भूपालतां ददति भोगपथावतीर्णः पाशाङ्कुशौ तव करे परिचित्य राग द्वेषौ जयन्ति परमार्थविदस्तु धन्याः एकत्र चापमितरत्नशरं च मत्वा व्यावर्तयन्ति हृदयं विषयान्धकूपात् उत्क्रान्तमान्तरमिदं शरणं जनानां मप्येति चन्द्रमिति है श्रुतयो वदन्ति आस्तामिदं मम तु देवि मुनोदु नैव लीनं दृढं वदन चन्द्रमसि त्वदीये विद्यात्मनो जननि तावकदन्तपङ्क्तेः वैमल्यमीदृतगिति वर्णयितुं चमः कः तत्सम्भवा यदमला वचसां सवित्री तन्मूलकं कव्यशोऽपि ततस्तरां यत् स्वच्छापि ते वहति यत् किल दत्तपङ्क्तिः निर्दलितदाडिमबीजशोभं तन्मे रजोव्यति करादिकपाटलानि चित्ते परं परिचयादिति चिन्तयामि अर्धं जित त्रिपुरमम्ब तव स्मिते चे दर्दान्तरेण च तथा भवितव्यमेव त्वच्चिन्तये जननि कारणसूक्ष्मरूप स्थूलात्मकत्रिपुरशान्तिकृते स्मितं ते मत्क्लेशदर्शनपरिद्रवदन्तरङ्ग हय्यङ्गवी न परिवाहनिभं जनन्याः अन्तस्तमोपहनु हमनु स्मरतां जनानां मन्दस्मितं भुवनमङ्गलमस्तु भूत्यै सांसिद्धिकाननसौरुह दिव्यगन्ध सान्द्रीकृतेन्दुष कलाकलिताभिवासं ताम्बूलसारमखिलागमबोधसारं मातर्विदेहि मम वक्त्रकलाचिकायां नासामणिस्तव शिवे चिरसंस्तवेन प्रत्याह्यते मनसि भाति तपोदनानाम् अज्ञानसन्ततिनिशात्ययसूचनार्थम् आविर्भवत्यसुरदेशिकतारकेव ताम्बूलगर्भपरिफुल्लकपोललक्ष्य ताटङ्कमौक्तिकमणिप्रतिबिम्बदम्भात् अस्तद्वयव्यतिकरामलसत्त्वमाद्यं वर्णं बिभर्ति जठरे तव वक्त्रबिम्बं दत्ते श्रियं बहुविधां कुशलानि दत्ते पदं सुरपतेरपि लीलयैव ईदृग्विधाम्ब तव दृष्टिरितोदिका वा नाद्यापि कर्णमतिवर्तितुमीश्वरीयं पाषाणकूटकठिने जनुदुर्विगाहे व्यर्थं महत्युपनिषद्विपिने प्रवृत्ता सेव्येतकेन तव लोचनचन्द्रिकेय मेनां निपातय सकृन्मयि तप्यमाने कामं शिवेन शमितं पुनरुज्जगार
दृष्टिस्तवेति किमियं जननी स्तुतिस्ते लीलाप्रसूदपुरुषार्थचतुष्टयाया तस्याः परं तु स भवत्यवयुत्यवादः सोमो जगज्जनयितेति यदाह वेदो नेदं लता परमिति भ्रमितव्यमार्यैः यः शैव वामत नुवर्ति भवदृगात्मा चन्द्रो जगत्सृजति तत्पर एष वादः सूच्यग्रवद्ध सुमती मनुवत्स मेरुं दुष्टिर्यदम्ब तव पश्यति दानशौण्डा दुष्टास्त्वया वयमपीह ततः स्मरामो वैशन्तमेव भवसागरमुत्तरङ्गम् वाणी निकेततनया घनसारगौराः कल्हारकेसररुचः कमलानुषङ्गात् मातर्जयन्ति शरणागतलोकचेतो मालिन्यमार्जनवशादसिता कटाक्षाः आकर्णमुल्लसति मातरपाङ्गदेशे कालज्जनेन घटिता तव भातिरेका शैवालपङ्क्तिरिव सन्ततनिर्जिहान कारुण्यपूरपदवी कलितानुबन्धः विश्वं सृजति हन्ति च यः कटाक्षो विश्वस्यतां कथमसौ चपलस्वभावः येषोऽपि यामनुसरल्लभते यशांसि तामेव विश्वसिमि देवि तवानुकम्पाम् अर्धं कलङ्करहिता करुणैव शम्भो रर्धं गुणास्तदितरे सकला समेताः इत्यम्ब सम्प्रति किल स्फुरितं रहस्यं सम्पश्यतो मम भवन्मय महिषमर्धम् अम्ब भ्रुवोस्तव विचेष्टितमप्रमत्तं सम्पश्यतां निज निजार्थनिदेशहेतोः तन्मूलदेशनिहिता निवृतासुराणां दुष्टे प्रयाति मृगनाभिविशेषकत्वं सारं कणं कणमघर्मरुचां सहस्रा सङ्गृह्य निर्मितमिदं तव वक्त्रबिम्बं तावत् सुधाकरकलङ्ककुलानि पश्चादेकत्र देवि निहितानि कचापदेशात् विन्यस्तमिन्द्रमणिकन्दलसुन्दरेषु केशेषु ते स्फटिकनिर्मलमिन्दुखण्डम् आधारसङ्गतिवशादसितायमान मिन्दीवरच्छदवतं सदशां बिभर्ति चिन्तामणिस्त्रिभुवनेश्वरि कौस्तुभश्च ख्यातो मणि तव गृहाङ्गणकुट्टिमस्तौ किं रत्नमत्यदुपलभ्य किरीटकोटिं वाचस्पतिप्रभृतयस्तव वर्णयन्तु प्रादुर्भवत्तरणिबिम्बशतारुणानि पर्याप्तशीतकिरणायुतशीतलानि शृङ्गारसारपरिवाहमयानि मात रङ्गानि केऽपि चरमे जनुषि स्मरन्ति प्रत्युग्रकुङ्कुमरसाकलिताङ्गरागं प्रत्यङ्गदत्तमणिभूषणजालरम्यं ताम्बूलपूरितमुखं तरुणेन्दुचूडं सर्वारुणं किमपि वस्तु ममाविरस्तु अर्धं स्त्रियस्त्रिभुवने सचराचरेऽस्मि न्यर्धं पुमांस इति दर्शयितुं भवत्या श्रीपुंसलक्षणमिदं वपुरादृतं य तेनासि देवि विदिता त्रिजगच्छरीरा निर्मासि संहरसि निर्वहसि त्रिलोकीं वृत्तान्तमेतमपि वेति न वा महेशः तस्येश्वरस्य गिरिजे तव साचर्या जातश्रुतिष्वपि जगज्जनकत्ववादः सत्तास्य खण्डसुखसंविदसि त्रिलोकी सर्गस्थितिप्रतिहतिष्वपि निर्व्यपेक्षा त्वामन्तरेण शिव इत्यवशिष्यते किं मर्दं शिवस्य भवतीत्यनभिज्ञवादः नास्मित्र विस्तपति नात्र विभाति यातो नास्य प्रवृत्तिमपि वेद जगत्समस्तम् अन्तःपुरं तदिदमीदृशमन्तकारे रस्मादृशास्तु सुखमत्र चरन्ति बालाः त्वत्सन्निधानरहितो मम मास्तु देश त्वत्त्वबोधरहिता मम मास्तु विद्या त्वत्पादभक्तिरहितो मम मास्तु वंश स्वच्छिन्तया विरहितं मम मास्तु चायुः
त्वं देवि यादृगसि तादृगसि त्वमीदृ गेवेति वक्तुमपि बोद्धुमपि क्षमः कः मामेव तावदविदन्तति पामरोऽहं मातस्तुतिं त्वयि समर्पयितुं विलज्जे काचित् कृताकृतिरिति त्वयि सार्पितेति कापि प्रमोदकणिका न ममान्तरङ्गे मौढ्यं मदीयमिह तद्यद्विदितं ममैव किं त्वम्ब विश्वसिमि दीनशरण्यतां ते कालानपास्य विषुवायन सङ्क्रमादि नस्तङ्गते हिमकरे च दिवाकरे च अम्ब स्मरेयमपि ते चरणारविन्द मानन्दलक्षणमपास्त समस्तभेदं चतुरध्यायीरूपं कलहंस्य वञ्चनं जगन्मातुः अपरब्रह्ममयं वपुरन्तः शशिखण्डमण्डनमुपासे इति श्रीनीलकण्ठदीक्षितविरचितः श्री आनन्दसागरस्तवः सम्पूर्णः।